नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। पश्चिमेष्या संघर्षे लघुतरे सदी भारत संविभाग विपण्याम् ओहरि विपण्यां नूतन आवेशः एव दृश्यते। स्वदेश विदेश निक्षेपकानां सजीव सानिध्ये सदी सूचिकाः नवमासस्य अत्युन्नतं स्थानम् आरुरोह। अनुस्यूततया अतीत त्रीणि दिनानि सेन्सेक्स निफ्टी च अत्यन्तं लाभधररीत्या एव सञ्चरतः। सेन्सस् 3+1,000 4+300 स्थाने च सञ्चरतः। प्रधान संविभागेषु श्रीराम फाइनान्स, जियोजित् फिनान्शियल सर्विस, टाटा स्टील्स, भारती एयरटेल च उन्नत श्रेणीषु आगताः सन्ति। बीन्स इति शाकम् अत्यन्तम् आरोग्यप्रददायी इति पठनं सूचयति। पोषकसमृद्धमिदं शाकं तन्तुभिः समृद्धं भवति। रक्तशर्करायाः परिमाणं नियन्त्रितुं शक्यम्। अस्मिंश्च मिनरल विटामिन प्रभृतिभिः सम्पुष्टानि सन्ति। कॉपर मूलकस्य सान्निध्यात् रक्तप्रवाहं सुगमं कर्तुं प्रतिरोधशेषिं वर्धितुमपि शक्यते। विटामिन B1 नाडीव्यूहप्रवर्तनं सुकरं कर्तुं शक्यं भवति। अस्थिनां दृढतां कर्तुं पाण्डुतायाः परिहारं च भवति बीन्स इति शाकम्। धन्यवादः।